प्राणं सन्तनौ प्राणातपानं सन्तनौ अपानात्यानं सन्तनौ यानाच्चक्षुषः सन्तनौ चक्षुषः श्रोत्रं सन्तनौ श्रोत्रात्मनः सन्तनौ मनसो वाचं सन्तनौ वाचः आत्मानं सन्तनौ आत्मनः पृथ्वीं सन्तनौ पृथ्व्यान्तरिक्ष्यं सन्तनौ अन्तरिक्षात् दिवः सन्तनौ दिवः सुवः सन्तनौ एवं जातिविधानस्य धार्मिकस्य तदा खगः ऊर्ध्वछिद्रेण गच्छन्ति प्राणास्तस्य सुखेन हि मुखं च चक्षुषी नासे कर्णौ द्वाराणि सप्त च येभ्यः सुकृतिनो यान्ति योगिनस्थलुरन्ध्रतः अपानात् मिलितप्राणौ योद्धा हि भवतः पृथक् सूक्ष्मीभूर्वतदा वायुः विनिष्क्रमति पुत्तलात् शरीरं च पतेत् पश्चात् निर्गते मरुतीश्वरे कालाहतं पतत्येवं निराधारो यथा द्रुमः पृथ्व्यां लीयते पृथ्वी आपशैव तदा शुच तेजस्तेजसि लीयेत् समीरस्थु समीरणे आकाशश्च तदाकाशे सर्वव्यापी च शङ्करः नित्यमुक्ता जगत्साक्षी आत्मदेहश्वजामर अस्ति देवः परब्रह्म स्वरूपी निष्फलः शिवः सर्वज्ञः सर्वकर्ता च सर्वेशो निर्मलोद्वयः अस्ति देवः परब्रह्म स्वरूपी निष्फलः शिवः सर्वज्ञः सर्वकर्ता च सर्वेशो निर्मलोद्वयः स्वयं ज्योतिरनाद्यन्तो निर्विकारः परात्परः निर्गुणः सच्चिदानन्दः तदंशाजीव सम्यकः अनाद्यविद्योपहतात् आद्यत ज्ञानो विस्फुल्लिङ्गकः तत्तज्जातियुतं देहम् आयुर्भोगं च कर्मजं प्रतिजन्म प्रपद्यन्ते तेषामपि परं पुनः सुसूक्ष्मलिङ्गशारीरम् अमोक्षादक्षरं खगः सुसूक्ष्मलिङ्गशारीरम् अमोक्षादक्षरं खगः सुसूक्ष्मलिङ्गशारीरम् अमोक्षादक्षरं खगः आयुषः प्राणं सन्तनौ प्राणातपानं सन्तनौ अपानात्यानं सन्तनौ यानाच्चक्षुषः सन्तनौ चक्षुषः श्रोत्रं सन्तनौ श्रोत्रात्मनः सन्तनौ मनसो वाचं सन्तनौ वाचः आत्मानं सन्तनौ आत्मनः पृथ्वीं सन्तनौ पृथ्व्यान्तरिक्ष्यं सन्तनौ अन्तरिक्षात् दिवः सन्तनौ दिवः सुवः सन्तनौ एवं जातिविधानस्य धार्मिकस्य तदा खगः ऊर्ध्वछिद्रेण गच्छन्ति प्राणास्तस्य सुखेन हि मुखं च चक्षुषी नासे कर्णौ द्वाराणि सप्त च येभ्यः सुकृतिनो यान्ति योगिनस्थलुरन्ध्रतः मुक्ता जगत्साक्षी आत्मदेहश्वजामर अस्ति देवः परब्रह्म
स्वरूपी निष्फलः शिवः सर्वज्ञः सर्वकर्ता च सर्वेशो निर्मलोऽद्वयः अस्ति देवः परब्रह्म स्वरूपी निष्फलः शिवः सर्वज्ञः सर्वकर्ता च सर्वेशो निर्मलोऽद्वयः स्वयं ज्योतिरनाद्यन्तो निर्विकारः परात्परः निर्गुणः सच्चिदानन्दः तदंशाजीवसम्यकः अनाद्यविद्योपहतात् आद्यत ज्ञानो विस्फुल्लिङ्गकः तत्तज्जातियुतं देहम् आयुर्भोगं च कर्मजं प्रतिजन्म प्रपद्यन्ते तेषामपि परं पुनः सुसूक्ष्मलिङ्गशारीरम् अमोक्षादक्षरं खगः सुसूक्ष्मलिङ्गशारीरम् अमोक्षादक्षरं खगः सुसूक्ष्मलिङ्गशारीरम् अमोक्षादक्षरं खगः आयुषः प्राणं सन्तनौ प्राणात् अपानं सन्तनौ अपानात् यानं सन्तनौ यानात् चक्षुषः सन्तनौ चक्षुषः श्रोत्रं सन्तनौ श्रोत्रात् मनः सन्तनौ मनसो वाचं सन्तनौ वाचः आत्मानं सन्तनौ आत्मनः पृथ्वीं सन्तनौ पृथ्व्यान्तरिक्षं सन्तनौ अन्तरिक्षात् दिवः सन्तनौ दिवः सुवः सन्तनौ एवं जातिविधानस्य धार्मिकस्य तदा खगः ऊर्ध्वछिद्रेण गच्छन्ति प्राणास्तस्य सुखेन हि मुखं च चक्षुषी नासे कर्णौ द्वाराणि सप्त च एभ्यः सुकृतिनो यान्ति योगिनस्थलुरन्ध्रतः अपानात् मिलितप्राणौ योद्धा हि भवतः पृथक् सूक्ष्मीभूर्वतदा वायुः विनिष्कमति पुत्तलात् शरीरं च पतेत्पश्चात् निर्गते मरुतीश्वरे कालाहतं पतत्येवं निराधारो यथा द्रुमः पृथ्व्यां लीयते पृथ्वी आपशैव तदासु च तेजस्तेजसि लीयेत् समीरस्थु समीरणे आकाशश्च तदाकाशे सर्वव्यापी च शङ्करः नित्यमुक्ता जगत्साक्षी आत्मदेहश्वजामर अस्ति देवः परब्रह्म स्वरूपी निष्फलः शिवः सर्वज्ञः सर्वकर्ता च सर्वेशो निर्मलोऽद्वयः अस्ति देवः परब्रह्म स्वरूपी निष्फलः शिवः सर्वज्ञः सर्वकर्ता च सर्वेशो निर्मलोऽद्वयः अनाद्यन्तो निर्विकारः परात्परः निर्गुणः सच्चिदानन्दः तदंशाजीवसम्यकः अनाद्यविद्योपहतात् आद्यत ज्ञानो विस्फुल्लिङ्गकः तत्तज्जातियुतं देहम् आयुर्भोगं च कर्मजं प्रतिजन्म प्रपद्यन्ते तेषामपि परं पुनः सुसूक्ष्मलिङ्गशारीरम् अमोक्षादक्षरं खगः सुसूक्ष्मलिङ्गशारीरम् अमोक्षादक्षरं खगः सुसूक्ष्मलिङ्गशारीरम्
शारीरम् अमोक्षादक्षरं खगः आयुषः प्राणं सन्तनौ प्राणात् अपानं सन्तनौ अपानात् यानं सन्तनौ यानात् चक्षुषः सन्तनौ चक्षुषः श्रोत्रं सन्तनौ श्रोत्रात् मनः सन्तनौ मनसो वाचं सन्तनौ वाचः आत्मानं सन्तनौ आत्मनः पृथ्वीं सन्तनौ पृथ्व्यान्तरिक्षं सन्तनौ अन्तरिक्षात् दिवः सन्तनौ दिवः सुवः सन्तनौ एवं जातिविधानस्य धार्मिकस्य तदा खगः ऊर्ध्वछिद्रेण गच्छन्ति प्राणास्तस्य सुखेन हि मुखं च चक्षुषी नासे कर्णौ द्वाराणि सप्त च एभ्यः सुकृतिनो यान्ति योगिनस्थलुरन्ध्रतः अपानात् मिलितप्राणौ योद्धा हि भवतः पृथक् सूक्ष्मीभूर्वतदा वायुः विनिष्कमति उत्तलात् शरीरं च पतेत् पश्चात् निर्गते मरुतीश्वरे आलाहतं पतत्येवं निराधारो यथा द्रुमः पृथ्व्यां लीयते पृथ्वी आपशैव तदासु च तेजस्तेजसि लीयेत् समीरस्तु समीरणे आकाशश्च तदाकाशे सर्वव्यापि च शङ्करः